गोपीनां नयनोत्पलार्चिततनुं गोपसङ्घावृतं गोविन्दं कळवेणुवादनपरं दिव्याङ्गभूषं भजे। कामदेवः कामबीजशिरोमणिः श्रीगोपालो महीपालः सर्ववेदङ्गपारगः धरणीपालको धन्यः पुण्डरीकः सनातनः गोपतिर्भूपतिः शास्ता प्रहर्ता विश्वतोमुखः आदिकर्ता महाकर्ता महाकालप्रतापवान् जगज्जीवो जगद्धाता जगद्धर्ता जगद्वसुः मत्स्यो भीमः कुर्भर्ता हर्ता वाराहमूर्तिमान् नारायणो ऋषिकेशो गोविन्दो गरुडध्वजः गोकुलेन्द्रो महाचन्द्रः सर्वरी प्रियकारकः कमलामुखलोलाख्यः पुण्डरीक स्वभावः दूर्वासः कपिलो भौमः सिन्धुसागरसङ्गमः गोविन्दो गोपतिर्गोत्रः काळिन्दी प्रेमपूरकः